ओ, श्री गायत्री स्तोत्र नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता मां सागरा नमस्ते संकासे सूर्यसावित्रिकेमले ब्रह्मविद्ये महाविद्ये वेदमातार्नमोऽस्तु ते अनन्तकोटिब्रह्माण्डव्यापिनि ब्रह्मचारिणी नित्यानन्दे महामाये परेशानि नमोऽस्तु ते त्वं ब्रह्म त्वं हरिः साक्षाद् रुद्रस्त्वमिन्द्रदेवता मित्रस्त्वं वरुणस्त्वं च त्वमग्निरश्विनो भगः पुषार्मामरुत्सांस ऋषयोऽपि मनीश्वराः पितरो नागयक्षांश्च गन्धर्वाप्सरसाङ्गणाः रक्षोभूतपिसा पिशाचा, चास्पिसा चाश्च त्वमेव परमेश्वरी ऋग्यदुस्सामविद्याश्च ह्यद्धर्वाङ्गिरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिताः पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मे सरस्वती सन्ध्या तुरीया त्वं महेश्वरी तत् तत्सद्ब्रह्मस्वरूपत्वं किञ्चित् सदसदात्मिका परात्परे सी गायत्री नमस्ते मातरम्बिके चन्द्रकलात्मिके नित्ये कालरात्रि स्वधेश्वरे स्वाहाकारेऽग्निवक्त्रे त्वां नमामि जगदीश्वरी नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहम् सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणि अपराधसहस्राणि सतानि च मत्तो जातानि देवेसि त्वं क्षमस्व दिने दिने अपराधसहस्राणि त्वसत्कर्म स च च मत्तो जातानि देवेसि त्वं क्षमस्य दिने दिने